श्री गुरुभ्यो नमः हरिः श्रीमद्भागवतम् कैंटो टू द कॉस्मिक मैनिफेस्टेशन चैप्टर थ्री प्यूर डिवोशन सर्विस द चेंज इन हार्ट उवाच एवं ये तन्निगदितं पृष्टवान् यद्भवान् मम नृणां जन्म्रियमाणानां मनुष्येषु मनीषिणां ब्रह्मवर्चसकामस्तु यजेत ब्रह्मणपतिम् इन्द्रम् इन्द्रियकामस्तु प्रजाकामप्रजापतीन् देवीं मायां तुष्णीकामस्तेजस्कामो विभावसुं वसुकामो वसून् रुद्रान् वीर्यकामोत वीर्यवान् अन्नद्यकामस्त्वदितिं स्वर्गकामोदिते सुतान् विश्वान् देवान् राज्यकामः साध्यान् संसादको विजाम् आयुष्कामोऽश्विनौ देवौ पुष्टिकाम इलां यजेत् प्रतिष्ठा काम पुरुषो रोदसी लोकमातरौ रूपापि कामो गन्धर्वान् स्त्रीकामोऽप्सर उर्वशीम् आधिपत्यकाम सर्वेषां यजेत परमेष्टिनम् यज्ञं यजेद्यशस्कामः घोषकामप्रचेतसं विद्याकामस्तु गिरिशं दाम्पत्यार्थ उमां सतीं धर्मार्थ उत्तमश्लोकं तन्तु तन्वन् पितॄन् यजेत् रक्षाकामपुण्यजनान् वोचस्कामो मरुद्गणान् राज्यकामो मनून् देवान् निरृतिं त्वविचरन् यजेत् कामकामो यजेत् सोमम् अकामपुरुषं परम् अकाम सर्वकामो वा मोक्षकाम उदारदीः तीव्रेण भक्तियोगेन यजेत पुरुषं परम् एतावान् एव यजताम् इह निःश्रेयसोदयः भगवत्यचलो भावो यद्भागवत संगतः ज्ञानं यथा प्रतिनिवृत्त गुणोर्मिचक्रम् आत्मप्रसाद उत यत्र गुणेष्वसङ्गः कैवल्य सम्मतपतस्वत भक्तियोगः को निर्वृतो हरिकता सुरतिं न कुर्यात् शौनक उवाच इत्यभिव्याहृतं राजा निशम्य परतर्षभः किमन्यत् पृष्टवान् भूयो वैयास किं ऋषिं कविम् एतच्छुश्रूषतां विद्वन्
स्फूतनोर्हसि भाषितुं कता हरि कतो दर्काः सतां स्युस्सदसि ध्रुवम् स वै भागवतो राजा पाण्डवेयो महारथः बालक्रीडनकैक्रीडन् कृष्णक्रीडां य आददे वैयासखिश्च भगवान् वासुदेवपरायणः उरुघाय गुणोदाराः सतां स्युर्हि समागमे आयुर्हरति वै पुंसाम् उद्यन्नस्तं च यन्नसौ तस्यर्ते यक्षणो नीत उत्तमश्लोकवार्तया तरव किं न जीवन्ति वस्त्रा किं न श्वसन्त्युत न खादन्ति न मेहन्ति किं ग्रामे पशवो परे श्वपिट्वराहोष्ट्रकरैः संस्तुतः पुरुषः पशुः न यत्खर्णपतोपेतो जातु नाम गधाग्रजः बिलेपथोरुक्रमविक्रमान्ये न शृण्वतः खर्णपुटे नरस्य जिह्वा सती दार्दुरिखे वसूथ न चोपगायत्युरुघाय घाताः भारपरं पट्टकिरीटजुष्ठम् अप्युत्तमाङ्गं न नमेन्मुकुन्दम् शावौखरौ नो कुरुते सपर्याम् हरेर्लसत्काञ्चन कङ्कणौ वा बर्हा इते ते नयने नराणां लिङ्गानि विष्णोर्न निरीक्षतो ये पादौ नृणां तौ ध्रुमजन्मभाजौ क्षेत्राणि नानुव्रजतो हरेर्यौ जीवं च वो भागवतान् ग्रिरेणुं न जातु मर्त्योऽपि लभेत यस्तु श्रीविष्णुपत्या मनुजस्तुलस्याः श्वसं च वो यस्तु न वेदगन्धम् ततश्मसारं हृदयं बथेधम् यद्गृह्यमाणैर्हरिनामधेयैः न विक्रियेतात यथा विखारो नेत्रे जलं गात्ररुहेषु हर्षः अतापि देह्यङ्गमनोनुकूलम् प्रभाषसे भागवतप्रधानः यदा ह वैया सखिरात्मविद्या विशारदो नृपतिं साधु पृष्टः हरिः ॐ तत्सत्